మన ముందు పెద్దలందరికీ నమస్కారం నేను ఆరాధ్య లక్ష్మి వల్లి సంగతి వాసవిని నేను శశి స్కూల్ నుండి వచ్చాను ఎనిమిదవ తరగతి చదువుతున్నాను ఇప్పుడు నేను చెప్పబోయేది భగవద్గీతలో పన్నెండవ అధ్యాయం ఓం శ్రీకృష్ణ పర బ్రహ్మణి నమ అనశోధ్యాయ భక్తి యోగ अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते एषाप्यक्षरमव्यक्तं तेषां के योगविक्तमः श्रीभगवानुवाच मय्या वेश्यमणो एमां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताम् एत्वक्षरमनिर्देश्यम् अव्यक्तां पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमजलं ध्रुवं सन्नियमयेन्द्रियग्रामं सर्वत्र समबुद्धयः त्रे प्राप्नुवन्ति मा रताः क्लेशोऽधिकतरस्तेषामव्यक्तासक्तचेतसाम् अव्यक्ता हि गरितुं देहवर्भिरवापद्यति एतु सर्वाणि कर्माणि मयि